உருவினிலே ஜான தாமரை மத கண் தவமா முனிவர் குருவினிலே ஞான தாமரை மத கண்டே

மலரும் கண்டிவரில் குருவின தாமரை மலரும் கண்டே கண்டு கருணை விழிகள் கனிவுடனோ கேட கருணை

भवशङ्करम् करुणावरुणालय पावयम् भव सागर दुःखविदू न गतम् रचया किल दर्शन तत्त्वविदम् भव शङ्करजे शि गमे शरणम् भवता जनता स्थिता भविता विचबोधविचारण चारुमते कलयेशरचि कविदे कवितम् भव शङ्करजे शि गवे शरणम् समयेव भवानि समजाय चेतसि कौ तुहिता मम वारयमोह महाजलधि भवशङ्करदेशि कमे शरणम् सुकृतेऽधिकृते बहुधा भव भविता समदर्शनलालसता अतिदीनमिमम् परिपालय भव शङ्करदेशि शरणम् जगतीमवितुम् चलितासु वयम् विचरन्ति महामगसश्चरतः मा किमांशु दिवात्र विभाति कुरु भव शङ्कर देशिकमे शरणम् गुरुपुङ्गव पुङ्गव केतनते समतामयता न हि कोऽपि सुधीः शरणागतवत्स रत त्वनिधि भव शङ्कर देशि गमे शरण शरणागत रत त्वनिर् भव शङ्कर देशि कमे शरण शरणागदवत्स रत त्वनिर्भव शङ्कर देशि कमे शरण विधितानमया विशदैक न च किञ्चन काञ्च धृतमेव विधेहि कृपां स गज भव शङ्कर देशि गवे शर कृपां स गजा भव शङ्कर देशि गवे शर कृपां स गजाम् भव शङ्कर देशि कवेशर श्रुतिस्मृति पुराणानामालयम् करुणालयम् नमामि भगवत्पादशङ्करम् लोकशङ्करम् गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात्परब्रह्मम् तस्मै श्रीगुरवेन्मग गुरवे सर्वलोकानाम् सजे भवरोगिनाम् श्री सर्वविद्यानाम् श्रीदक्षिणाम् नमः